ओम लक्ष्मी नारायणाभ्यां ओम नमः। महेश्वराभ्यां नमः। सखीपुरन्दराभ्यां नमः। माता पितृचरणकमलेभ्यो नमः। सर्वेभ्यो देवेभ्यो नमो नमः। देवत्वप्रधानाय सांगसपरिवार महागणेशाय नमः। पुण्यं पुण्याहं दीर्घमायुरस्ति भवन्तः ब्रुवन्तो। पुण्यं पुण्याहं दीर्घमायुरस्तु। सुखसैकदन्तस्य कपिलो गजकर्णक। लम्बोदरस्य विघ्नासो विनायकः। दुर्गणाध्यक्षो भालचन्द्रो गजानन। द्वादशैतानि नामानि अपटे शृणुयादिभिः। विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा। सङ्ग्रामे सङ्कटे चैव विघ्नस्तस्य न जायते। शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं। प्रसन्नावदनं ध्यायेत् सर्वविघ्नोपशान्तये। विनायकं गुरुं भानुं ब्रह्म विष्णु महेश्वरा। सरस्वतीं प्रणम्याधौ सर्वकार्यार्थसिद्धये। जन्मादाय विष्णोर्विष्णुः श्रीमद्भगवतो महापुरुषस्य विष्णोराज्ञया प्रवर्तमान सत्यब्रह्मणः दिव्यपराधे श्रीश्वेतवाराहकल्पे सप्तमे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे कलियुगं चरणे भारतवर्षे गुर्जरप्रदेशे कर्णावत्यान्तराले अत्राद्य महामाङ्गल्य भरतमासोत्तमे मासे पौषमास शुक्लपक्षीय प्रतिपत्तिभौ भौमवासरानवित्ताय काश्यप गोत्रोत्पन्न वेद शाखा वैश्रुतस्य वैष्णव धर्मपरायणः जजमानो अहं मम आत्मनः श्रुति स्मृति पुराणोक्त पुण्यफल प्राप्ति अर्थम दशविध शुभलक्ष्मी प्राप्ति अर्थम भगवतः श्री कृष्ण चरण कमले अविच्छिन्न रति भक्ति प्रीति प्राप्ति अर्थम आयोजित श्रीमद् भागवत सप्ताहे षष्ठे अहनि प्राप्ते कृष्ण रुक्मणी उद्वाहे यथाशक्ति गणेश स्मरण पूर्वक आगत वर मधुपर्क अर्चनम अहं करिष्ये। विदेक्षु देक्षोर्धमधस्समन्तात् अन्तर्बहिर्भगवान् नारसिंहः। भयं लोकभयं स्वनीलं स्वतेजसा ग्रस्तसमस्ततेजाः। नमस्करोमि। हस्ते पुष्पं गृहीत्वा गणेशं ध्यायेत्। ॐ हरिः ॐ गणानां त्वा गणपतिगो हवामहे प्रियाणां त्वा प्रियपतिगो हवामहे निधीनां त्वा निधिपतिगो हवामहे वसो मम। सिद्धिबुद्धि सहित महागणेशाय नमः। ध्यायामि चिन्तयामि सकलोपचारार्थे गन्धाक्षतपुष्पाणि समर्पयामि। अस्मिन् मण्डपे आगतस्य विष्णुस्वरूपवरस्य मधुपर्केण अर्चनमहं करिष्ये। भो साधु आसां मधुपर्केण अर्चयिष्ये अर्चयामि अर्चय। आदो विष्टरं गृहीत्वा प्रभु पधार्યા છે સુંદર માધવપુરના માંડવામાં અને કન્યાદાન દાતા એ પ્રભુને પ્રથમ સુંદર દિવ્ય પવિત્ર આસન પ્રદાન કરે છે। લૌકિક લગ્નમાં પણ લગ્ન કરવાના દિવસે જે વરરાજા છે એ વિષ્ણુ સ્વરૂપ શાસ્ત્રએ માન્યો છે માટે સંતની સજ્જનની જે રીતે પૂજા થાય એ જ રીતે વરની પણ પૂજા થાય છે। અહીં તો સાક્ષાત પુષ્ટિ પુરુષોત્તમ પ્રભુ બિરાજ્યા છે। આસન પ્રદાન થશે। ઓમ વર્ખોસ્મિन् समानानां मुज्जतामिह सूर्यः तामवितिष्ठामि धौमाकश्चाभिलाषते। विष्टरो विष्टरो विष्टरः प्रतिगृह्यतां प्रतिगृह्णामि। प्रथम विष्टरो आसनतले एतावानस्य महिमा तो जयास्य पुरुषः। पारोस्य विश्वाभूत
भूतानि त्रिपादस्यामृतं विधि ॐ पादार्थमुदकं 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 प्रतिगृह्यतां प्रतिगृह्णामि ततः द्वितीयविष्टरो गृहीत्वा द्वितीयविष्टरो विष्टरः प्रतिगृह्यतां प्रतिगृह्णामि द्वितीयविष्टरो पादतले संस्थाप्य अर्घो अर्घ्यः प्रतिगृह्यतां प्रतिगृह्णामि आचमनीयमुदकमाचमनीयं प्रतिगृह्यतां प्रतिगृह्णामि मधुपर्कं गृहीत्वा मधुपर्कः प्रतिगृह्यतां प्रतिगृह्णामि ततो आचमनीयमुदकमाचमनीयं प्रतिगृह्यतां प्रतिगृह्णामि गन्धां सत्पुष्पं गृहीत्वा ओमिदं विष्णुर्विचक्रमे त्रिधानि दधे पदं समौढवस्य पार्श्वसुरे स्वाहा विष्णुस्वरूपाय ब्रह्मालिने नमः सर्वोपचारार्थे गन्धाक्षतपुष्पाणि समर्पयामि अंतरपटम निस्सार्य कन्या पक्ष वाला मामा હોય કે જે કન્યાને ધીરે ધીરે કદાચ કરણ નહીં આવે તો પ્રસાદ લઈ અંદર પડાવશે મંગલાષ્ટકનું પઠન થશે અને અહીં કન્યાનું આગમન થશે शुक्रं सुखं सौशनी राहुल पदं करोति विपुलं केतुकुलस्योन्नते नित्यं प्रीतिकरा भवन्तु भवतां तुल्या सदा मङ्गलम् सुमुहूर्त सावधान कृष्णगन्धे सावधान मदनबद्ध फल सावधान कन्यादान दाता सावधान मंडप मध्ये कन्या आगमनं शुभम् सरसिजनिलये सरोज हस्ते धवलतना शुभगन्धमाल्य शोभे भगवती हरिवल्लभे मनोगे त्रिभुवनभूतिकरी प्रसीद मह्यम् ॐ श्रीश्च ते लक्ष्मीश्च पत्न्या वहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनो व्यातं सन्निधानम् ॐ वैखान सर्वलोकं वैखान लक्ष्मीं च पूजयेत् सर्वोपचारार्थे गन्धाक्षतपुष्पाणि समर्पयामि मालिकां पुष्पमालिकां च गृहीत्वा मालिकां दद्यात्
પ્રભુના દિવ્ય વિવાહ સંસ્કાર કરવા બેઠેલા બંને પક્ષે પરસ્પર માલ્યાર્પણ કરી લો. ત્યારબાદ પ્રભુને અને દેવી રૂકમિણીને માલ્યાર્પણ થશે. બહેનો પેલા ભાઈઓને હાર પહેરાવે, એમના દીકરાઓ તાલી પાડે, કારણ કે એ લોકો નહોતા લગ્નમાં. જય હા, એ ત્યારે નહોતા. ચાલો. કન્યા પક્ષ માલાજી લઈ દેવી રૂકમિણીજીને સ્પર્શ કરી અને ઠાકોરજીને માલાજી ધરાવીશું. કન્યા પક્ષ એ ઊભા થઈ માલાજી લઈ દેવી રૂકમિણીજીને સ્પર્શ કરાવી અને ઠાકોરજીને શ્રીકંઠમાં માલાજી ધરાવી. વનમાલી નદી શાંગે શંખે ચક્રે ચ નંદકે શ્રીમન્નારાયણો વિષ્ણુ વાસુદેવો રક્ષતો. ત્યારબાદ વર પક્ષ પ્રભુને માલાજી સ્પર્શ કરાવી દેવી રૂકમિણીજીને માલ્યાર્પણ કરશો. ઓમ યા શ્રી સ્વયં સુકૃતિનામ ભવને સ્વલક્ષ્મી પાપાત્મનાં કૃતદયામ હૃદયેષુ બુદ્ધે સત્તા સદા પ્રભવસ્ય લજ્જા તાં ત્વામૃતા સ્વપરિપાલયતે શુભમ ભવતુ.